वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षा मिमां हरः तदा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः अरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् स नः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीका विशालाक्षौ चीरकृष्ण जिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रो दशरथ सैतौ भ्रातरौ रामलक्ष्मणौ शरण्ये सर्वसत्त्वानां श्रेष्ठा सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायेतां नो रघुत्तमौ आत्त सज्जधनुषा विहस्रुषा वक्षयासुग निषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पदि सदैव गच्छतां सन्नद्धः कवची खड्गी चापबाणाधरो युवा गच्छन् मनोरथान्नच्च रामः पातु स लक्ष्मणः रामो दाशरथी सूरो लक्ष्मणानुचरो बलि काकुत्सः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमानप्रमेयपराक्रमः इत्येतानि जपेन्नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादळस्यां पद्माक्षं पेतवासनं स्तुवन्ति नामाभिर्यैर्वर्णते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्स्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नादाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र वर्णौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र शरणौ शरणं प्रपद्ये माता रामो मच्चिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयाळु प्रियान्नं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जन्मकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्।